हे बालक, मम 50 रूप्यकपत्रं पतितं कुत्रापि दृष्टवान् वा? अहं न दृष्टवान्। अहम् इदानीमेव गृहात् आगच्छामि। मम माता शाकानि आनय इति 50 रूप्यकपत्रं दत्तवती। एतत्तु मम पत्रमेव। चोरः वा? गच्छ। हे बालक, मम धनं तु मम सकाशे एव अस्ति। एतत् भवतः धनं स्वीकुरु। अहं भवतः धनं स्वीकृतवान्। किमर्थं किमपि न उक्तवान्? विद्या ददाति विनयम्।